सहस्रबाहुः सर्वाङ्गशरण्यः सर्वलोककृत् पवित्रं त्रिगुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गवस्तिर्ब्रह्मकृद्ब्रह्म ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजास्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्यस्तरणो नरः चण्डिकारमहासृग्वी नीलमौलिस्पिनाकभृत् उमापतिरुमाकान्तो जाह्नवीमृदुमाधवः वरो वराहो वरदो वरेण्यस्तु महात्मनः महाप्रसादो दमनः शत्रुघाश्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपाश्रमुखो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो मृतेश्वरः साध्यर्षिर्वसुरादित्यो विभस्वासरितामृतः व्यासस्वर्गस्तु संक्षेपो विस्तरः पर्ययो नरः ऋतुसंवत्सरो मासः पक्षः सङ्ख्यासमापनः कणाकाष्ठालवामात्रा मुहूर्ताः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमध्यस्तु दीर्घमः सरसव्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं निर्वाणं प्राणनं चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरो देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रही देवादिदेवो देवश्चिर्देवासुरबलप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो जिष्यो देवतात्मात्मकं भवः उद्भित्रिविक्रमो वैद्यो विरगो नीरजो मरः ईद्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरश्रभः विबुधोऽग्रमरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तशोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजस्तर्गः पवित्रः सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवच्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धबोधार्थो चिन्त्यस्तस्य व्रतश्रुतिः व्रताधिपः परं ब्रह्म भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् यथा प्रधानं भगवान् भक्त्यास्तु मया यं न ब्रह्मादयो देवा विदुस्तस्मेन नश्ययः स्तोतव्यमच्चं वन्द्यं च कश्चोष्यति जगत्पतिम् भक्त्यात्मेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिस्तुवदेवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्ते तेन तत्पराः
पूज्यमानो महादेवः तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिकाश्च बहुभिर्जन्यभिस्तवैः भक्त्या ह्यनन्यमीशानं परं देवं सनातनं कर्मणा मनसा वाचा भावेनामिततेजसः शयानाजाग्रमाणाश्च व्रजन्नुपविशं तथा उन्मिषन्निविशंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तश्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तस्तूयमानाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतभावस्य भवेर्भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरनन्या धर्मभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतस्येवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निर्मला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम् येन यान्ति पटां सिद्धिं तत्त्वा भगतचेतनः ये सर्वभावानुगता प्रपद्यन्ते महेश्वरम् प्रसन्नवत्सलो देवः संसारार्तां समुद्धरेत् एवमन्येन कुर्वन्ति देवाः संसारमोचनम् मनुष्याणामृते देवं नान्यासिक्तिस्तपोबलम् ईदेनेन्द्रकल्पेन भगवान् सरस्वतिः कृत्तिवासास्तुतः कृष्णपण्डिना शुभबुद्धिना तवमेतं भगवतो ब्रह्मा स्वयमधारयत् लीयते च स बुध्येत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं कौशलं तथा एवमेतत् पठन्ते य एकभक्त्या सुशङ्करे या गतिस्ताङ्ख्ययोगानां व्रजन्ते तां गतिं तथा स्वमेनं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्धमेकं शिरेभक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितं ब्रह्मा प्रोवाच चक्राय चक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तन्निवागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसत्मनि तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय स्वाध्याय मनुरिष्टाय धीमते यमाय प्राह भगवान् साध्यो नारायणोऽसुरः नाचिकेताय भगवानाथ वैवस्वतो यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत मार्कण्डेयान् मया प्राप्तो नियमेन जनार्दन तवाप्यहमनुश्रद्धस्तवं दद्याम्यविश्रुतं स्वद्यमारोग्यमायुष्यं धन्यं वेदेन संवितं नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसाः पिशाचायातु दानावा